श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 83तमः सर्गः। भरतलक्ष्मणयोरागमनम्। तच्छ्रुत्वा भाषितं तस्य रामस्याक्लिष्टकर्मणः द्वार्स्थः कुमारावाहूय राघवाय न्यवेदयत्। दृष्ट्वा तु राघवः प्राप्तौ प्रियौ भरतलक्ष्मणौ परिष्वज्य तदा रामः वाक्यमेतदुवाचः। कृतं मया यथा तथ्यं द्विजकार्यम् अनुत्तमं धर्मसेतुम् अतो भूयः कर्तुम् इच्छामि राघवौ। अक्षय्यश्चाव्ययश्चैव धर्मसेतुर्मतो मम धर्मप्रसाधकं ह्येतत् सर्वपापप्रणाशनम्। युवाभ्याम् आत्मभूताभ्याम् राजसूयम् अनुत्तमं सहितो यष्टुमिच्छामि तत्र धर्मो हि शाश्वतः। इष्ट्वा तु राजसूयेन मित्रः शत्रुनिबर्हणः सुहृतेन सुयज्ञेन वरुणत्वम् उपागमत्। सोमश्च राजसूयेन इष्ट्वा धर्मेण धर्मवित् प्राप्तश्च सर्वलोकेषु कीर्तिस्थानं च शाश्वतम्। अस्मिन्नहनि यच्छ्रेयः चिन्त्यतां तन्मया सह हितं चायति युक्तं च प्रयतौ कर्तुमर्हतः। श्रुत्वा तु राघवस्यैतत् वाक्यं वाक्यविशारदः भरतः प्राञ्जलिर्भूत्वा वाक्यमेतदुवाचः। त्वयि धर्मः परः साधो त्वयि सर्वा वसुन्धरा प्रतिष्ठिता महाबाहो यशश्चामितविक्रमा। महीपालाश्च सर्वे त्वां प्रजापतिमिवामराः निरीक्षन्ते महात्मानं लोकनाथं यथा वयम्। प्रजाश्च पितृवद्राजन् पश्यन्ति त्वां महाबला पृथिव्या गतिभूतोऽसि प्राणिनामपि राघव। सत्वमेवं विधं यज्ञम् आहर्तासि कथं नृप पृथिव्यां राजवंशानां विनाशो यत्र दृश्यते। पृथिव्यां ये च पुरुषाः राजन् पौरुषमागताः सर्वेषां भविता तत्र संक्षयः सर्वकोपजः। सत्वं पुरुषशार्दूल गुणैः अतुलविक्रम पृथिवीं नार्हसे हन्तुं वसे हि तव वर्तते। भरतस्य तु तद्वाक्यं श्रुत्वामृतमयं तदा प्रहर्षम् अतुलं लेभे रामः सत्यपराक्रमः। उवाच च शुभं वाक्यं कैकेय्यानन्दवर्धनं प्रीतोऽस्मि परितुष्टोऽस्मि तवाद्य वचनेन घा।
इदं वचनमक्लीबं त्वया धर्मसमाहितं व्याहृतं पुरुषव्याघ्र पृथिव्याः परिपालनम् येष्यदस्मदभिप्रायात् राजसूयात् क्रतोत्तमात् निवर्तयामि धर्मज्ञा तव सुव्याहृतेन च लोकपीडाकरं कर्म न कर्तव्यं विचक्षणैः बालानां तु शुभं वाक्यं ग्राह्यं लक्ष्मणपूर्वजा तस्मात् शृणोमि ते वाक्यं साधुयुक्तं महामते। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 83तमः सर्गः।